अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। ट्रम्प ज़ेलेन्स्की इत्येतयोः मध्ये व्हाइट हाउस इत्यत्र मन्त्रणा। रूस यूक्रेन संघर्षावसानाय पुतिन इत्येतेन समं मेलनार्थं सहमतः ज़ेलेन्स्की इत्येषः। तत्रैव ट्रम्प इत्येषः पुतिन इत्येतेन समं संवादानन्तरं प्रकाशितवान् त्रिपक्षीयवार्तायाः संकेतम्। भारत चीन सीमा प्रकरणे संघटितं विशेषदलम् अद्य कुर्यात् उपवेशनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः उभयोः देशयोः मध्ये सुष्ठु सम्बन्धानां कृते सीमायां शान्तिम् आवश्यकीं प्रतिपादितवान्। तावत् चीन देशस्य विदेशमन्त्री अद्य प्रधानमन्त्रिणं नरेन्द्र मोदिनं मिले। लोकसभायाम् अद्य भारतीय प्रबन्धन संस्थान संशोधन विधेयकं चर्चायै अभ्युपगमनाय च सूचीबद्धम्। तत्रैव राज्यसभायाम् उत्खनन विकास विनियमन संशोधन विधेयकं चर्चायै स्यात् उपस्थापितम्। मुम्बई महानगरे इतोपि प्रचण्डवृष्टेः अनुमानम्। ऋतुविज्ञान विभागेन प्रकाशिता रक्तसञ्चेतना। सर्वे विद्यालयाः महाविद्यालयाः पिनद्धाः। तत्रैव जम्मू संभागे अपि प्रचण्डवृष्टिपातेन विद्यालयाः महाविद्यालयाः पिनद्धाः। क्रीडावार्तायाम् आगामि क्रिकेट एशिया चषक प्रतियोगितायै भारतीय पुरुषदलस्य चयनम् अद्य। तत्रैव ऑस्ट्रेलिया दलं विरुध्य एकदिवसीय क्रिकेट क्रीडा श्रृंखलायाः अथ एकदिवसीय विश्वचषक प्रतियोगितायाः कृते महिलादलस्य अपि घोषणा अद्यैव। इदानीं वार्ताः विस्तरेण। संयुक्तराज्यामेरिकादेशस्य वाशिंग्टन नगरे यूक्रेन देशस्य भविष्यमालक्ष्य महत्वपूर्णा मन्त्रणा गतदिने समाचरिता। एतस्यां मन्त्रणायां यूक्रेन देशस्य राष्ट्रपतिः ज़ेलेन्स्की इत्येषः संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना ट्रम्प इत्येतेन समं मेलनं कृत्वा शान्तिसन्धिविषयं समेत्य अनेकेषु प्रकरणेषु चर्चां कृतवान्। एतस्मिन् उपवेशने ज़ेलेन्स्की इत्येतेन समं ब्रिटेन देशस्य प्रधानमन्त्री कीर स्टार्मर, फ्रांस देशस्य राष्ट्रपतिः इमैनुएल मैक्रों, जर्मनी देशस्य चांसलर इति पदासीनः मर्ज इत्येषः अथ यूरोपीय संघस्य महासचिवः अपि उपस्थिताः आसन्। तावत् संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः एतां मन्त्रणाम् अनुशंसितवान् अथ उक्तवान् यत् त्रिपक्षीयोपवेशने रूस देशस्य राष्ट्रपतिः पुतिन इत्येषः नूनं हि सार्थकान् पदक्रमान् उत्थापयिष्यति, यद्धि प्रभावितेभ्यः जनेभ्यः लाभप्रदः भविष्यति। I think you'll see that President Putin really would like to do something also. I think when we set that up, when we do, I think it's going to be when, not if. I think you're going to see some really positive moves. I know there's over 1,000 prisoners, and I know they're going to release them. Maybe they're going to release them very soon, like immediately, which I think is great. But we're going to set that up today after this meeting. So very good and great remarks. I appreciate it. तत्रैव वाशिंग्टन नगरे जाते उपवेशने ज़ेलेन्स्की इत्येषः सुरक्षा प्रतिबद्धता विषये ट्रम्प इत्येतस्य विचारं प्रशंसितवान्। असौ कथितवान् यत् यूक्रेन रूस देशयोः मध्ये जायमानं संघर्षं समापयितुं ट्रम्प इत्येषः निर्णायक भूमिकां निभालयति। उपवेशनावधौ सर्वैः पक्षैः भविष्ये यथाशीघ्रं संघर्षं समापयितुं त्रिपक्षीय मन्त्रणायाः प्रस्तावः उपस्थापितः। We will discuss on the level of leaders during trilateral meeting, and President Trump will try to organize such meeting, and he said that he will come or not come. Ukraine will be happy if you both participate. Want me there, I will be there. Yeah, thank you. And I think this is very important. Yes, so security guarantees, bringing kids back.
रूस देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्येषः प्रधानमन्त्रिणा नरेन्द्र मोदी इत्येतेन समं दूरभाषिकं संवादं कृतवान्। अत्रान्तरे राष्ट्रपतिः पुतिन् इत्येषः संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्येतेन समं नातिचिरमेव अलास्का स्थले समाचरिते वार्ताविषये सूचितवान्। तावत् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतं सदैव यूक्रेन संघर्षस्य शान्तिपूर्णं समाधानं समीहते। अत्रान्तरे देशद्वयेन मिथः रणनीतिकसहभागितां सुदृढीकर्तुं सहमतिः अपि व्यक्ता। अन्ताराष्ट्रियान्तरिक्षस्थात्रं गतः भारतस्य प्रथमान्तरिक्षयात्री ग्रुप कैप्टन शुभांशु शुक्लः गतदिने प्रधानमन्त्रिणं नरेन्द्र मोदिनं मिलितवान्। अत्रान्तरे शुभांशु शुक्लः अन्ताराष्ट्रियान्तरिक्षस्थात्रात् प्राप्तानि पृथिव्याः छायाचित्राणि प्रधानमन्त्रिणे मोदिने प्रदत्तवान्। सहैव असौ अन्तरिक्षगतान् निजानुभवान् अपि प्रधानमन्त्रिणा समं संविभाजितवान्। तावत् प्रधानमन्त्री नरेन्द्र मोदी शुभांशु शुक्लेन समं मेलनानन्तरं सामाजिके सञ्जालपटले एक्स इत्यत्र तदीयं प्रशंसां कृतवान्। अथ लिखितवान् यत् शुभांशु शुक्लेन समं सुष्ठु वार्ता समाचरिता। आवाभ्याम् अन्तरिक्षे तदीयानुभवान्, विज्ञाने प्रौद्योगिक्यां च प्रगतिम् अथ भारतस्य महत्वाकांक्षिणं गगनयानाभियानं समेत्य अनेकेषु विषयेषु चर्चा कृता। भारतं तदीयोपलब्धिम् अवलम्ब्य गर्वान्वितम् अस्ति। भारतयात्रारतः चीनदेशीयः विदेशमन्त्री वांग यी इत्यसौ अद्य प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिलेत्। सहैव भारत-चीन-सीमा-प्रकरणे संघटितस्य विशेषदलस्य अपि अद्य उपवेशनं भवेत्। इतः पूर्वं विदेशमन्त्री डॉक्टर एस जयशंकरः चीनदेशीयेन स्वसमकक्षीयेण वांग यी इत्येतेन सह द्विपक्षीयां वार्तां कृतवान्। देशयोः मिथः द्विपक्षीयसम्बन्धानां दृढीकरणपरा विस्तृता चर्चा तत्र समजायत। भारत-चीन-सम्बन्धान् इतोपि अग्रे सारणाय उपवेशने सबलं नेतृभ्याम् उपस्थापितम्। एतस्मिन् हि विषये अत्र उपवेशने प्रमुखेषु त्रिषु मूलभूतसिद्धान्तेषु तन्नाम पारस्परिकसम्माननं, पारस्परिकसंवेदनम् अथ पारस्परिकहितानि इत्येतेषु चिन्तनम् अभवत्। एतेषु वर्षेषु आगताः समस्याः अवलोक्य विभिन्नेषु क्षेत्रेषु देशाभ्यां परस्परं सहयोगितायै प्रतिज्ञातम्। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् आतङ्कवादस्य सर्वस्वरूपाणि विरुध्य युद्धम् अस्माकीना प्राथमिकता अस्ति इति। I welcome you and your delegation to India at the start of your visit for the 24th round of talks between the special representatives of India and China. This is also the first visit by a Chinese minister since our leaders met in Kazan in October 2024. This occasion provides us an opportunity to meet and review our bilateral ties. It is also an appropriate time to exchange views on the global situation and some issues of mutual interest. लोकसभायाम् अन्ताराष्ट्रियान्तरिक्षकेन्द्रे भारतस्य प्रथमान्तरिक्षयात्रिणः अथ 47-अधिक-2000 यावत् विकसितभारतार्थम् अन्तरिक्षकार्यक्रमाणां महत्त्वपूर्णभूमिकायां ह्यः प्रभृति समारब्धा चर्चा अद्य अग्रे प्रवर्धेत। ह्यः एतस्मिन् विषये विज्ञानप्रविधिमन्त्री डॉक्टर जितेन्द्र सिंहः चर्चाम् आरब्धवान् आसीत्। तत्रैव विपक्षिदलानां विरोधे सत्यपि संसदि महत्त्वपूर्णानि विधायिकार्याणि दृष्टिं गतानि। ह्यः लोकसभायां प्रशासनेन जनविश्वाससंशोधनविधेयकं प्रस्तुतम्। एतेन माध्यमेन 350 प्रावधानेषु संशोधनप्रस्तावः उपस्थापितः अस्ति। एतस्य उद्देश्यं व्यापारादिकं सुगमं कर्तुं कनीयापराधेषु दण्डप्रावधानं समाप्य तद्युक्तीकरणम् अस्ति। लोकसभायां शिक्षामन्त्री धर्मेन्द्र प्रधानः ऐषमः भारतीय प्रबन्धन संस्थान संशोधन विधेयकं प्रस्तुतवान्। तावत् अद्य चर्चायाः अनन्तरं पारितं भवेत् एतद् विधेयकम्। अपरत्र राज्यसभायां गतदिने ऐषमः भारतीय पत्तन विधेयकं पारितं गतम्। अद्य तावत् खाति खनिज विकास विनियमन संशोधन विधेयकं भवेत् चर्चा। देशस्य अनेकेषु राज्येषु अतिवृष्टिः अथ जलप्लवस्य स्थितिः अवलोक्यमाना अस्ति। जनजीवनम् एतेन अव्यवस्थितं जातमस्ति।
जम्मूकाश्मीरतः ओडिशाराज्यम् उत्तरप्रदेशं च यावत् नदीनां जलस्तरः अभिवृद्धः अस्ति। आवासीयवसतयः जलमग्नाः सन्ति। जम्मूकाश्मीरस्य रजौरी पुंछ इत्येतयोः क्षेत्रयोः नदीनां जलस्तरः सङ्कटचिह्नात् ऊर्ध्वं गतः अस्ति। एतस्मिन् च समये प्रशासनेन तत्र सञ्चेतना प्रकाशिता अस्ति। ओडिशाराज्यस्य मल्कानगिरीस्थले राष्ट्रियराजमार्गे पुटेरु सेतोः जलमग्नता कारणेन यातायातः सर्वथा पिनद्धः जातः। उत्तरप्रदेशस्य कनौज मुरादाबाद इत्येतयोः स्थानयोः अपि गङ्गायाः जलस्तरवर्धनेन अनेके ग्रामाः जलप्लवस्थितिं सम्मुखीकुर्वन्ति। जनाः स्वगृहाणि ततः त्यक्तवन्तः। यद्यपि स्थानीयप्रशासनद्वारा साहाय्योद्धारकार्यं तत्र प्रवर्तमानमस्ति, परं सततं जायमानेन वृष्टिकारणेन स्थितिः गम्भीरा एव अस्ति। तत्रैव मुम्बई महानगरे अपि प्रचण्डवृष्टिः जायमाना अस्ति। ऋतुविज्ञानविभागेन रक्तवर्णीया सञ्चेतना तत्र प्रकाशिता अस्ति। तत्रैव सर्वे विद्यालयाः महाविद्यालयाः अपि तत्र पिनद्धाः सन्ति। क्रीडावार्तायां क्रिकेट क्रीडायाम् एशिया चषक प्रतियोगितायै भारतीयदलस्य घोषणम् अद्य भवेत्। एशिया चषक प्रतियोगिता सेप्टेम्बर् मासस्य 9 दिनाङ्कतः संयुक्तारबामीरात देशे समारप्स्यते। भारतीयचयनकर्तृभ्यः एतस्मै प्रतियोगितायै दले क्रीडकाणां निर्णयः न सरलः भवेत्। तत्रैव ऑस्ट्रेलिया दलं विरुध्य एकदिवसीय क्रिकेट क्रीडा श्रृङ्खलायाः अथ एकदिवसीय विश्वचषक प्रतियोगितायै अपि महिलादलस्य घोषणा अद्यैव भवेत्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।